निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। भारती करुणापात्रं भारती पदभूषणं भारती पद्मारूढं भारती गिरिशमाश्रये। सृष्टो या सर्वकर्मा जगदवलम्बितो पालिनी याचरौत्री संहारे चापि यस्या जगदिदमखिलं क्रीडनं या परात्या पश्यन्ति मध्यमातो तदनु भगवती मैत्री वर्णरूपा सा अस्मद्वाचां प्रसन्ना इति हरिगिरिशादादिता करोतु। ॐ सहस्रचैतन्यरूपां ताम् आद्यां विद्यां च धीमहि बुद्धिं ज्ञानप्रचोदयात्। या विद्या विद्यते श्रुतिपदे शक्तिसहस्रनामया सर्वज्ञा भवबन्धचित्तनिपुणा सर्वाश्रये संस्थिता। दुर्ज्ञेया सुदुरात्मविश्वमुनिभिः नान्यास्पदं प्रापिता प्रत्यक्ष भवति न सा भगवती। सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। तस्यै दयाभिषेक्या हृदेति मत्वा मतिमान् विरिञ्चिः प्रबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैः भवति मनोषीत्। प्रसन्ना च भवस्य क्षणमेव देवः निद्राविमुक्तो हरिरुदितो भूत्। अधैशरीरं मधुकैटभाभ्यां विरिञ्च्यमालोक्य हरिर्जगाद। अलम्भयेनाहमिमौ सुरारी हन्तास्मि शीघ्रं समरेत्र पश्य। एवं हरौ वक्तरि तत्र दैत्यौ रणौ सुखौ प्राप दुरिद्धगर्भौ तयोरविज्ञाय बलं मुरारिः युद्धोद्यतोऽभूत् अजरक्षणार्थम्। महानि तुभ्यः जेतुं यतिष्ये अहमिमांसु शक्ता तदर्थशक्तिं मम देहि नित्यं निद्रालसो मा सपमानि मातः। काली काली महाकाली भद्रकाली नमोऽस्तुते। कुलं च कुलधर्मं च मां च पालय पालय। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। जय पराशक्ति की जय। त्वं तामसी सुप्तरामारुषा मोहन ताम्रलोचना एकार्णवे घोर रणोत्सुकान् हरिं दैत्यौ च तौ स्मेरमुखी समैक्षदाः। पश्यत्यजे बाहुरणं मुरारिणा कृत्वा मधुशान्तिमवाप सत्वरम् अभ्येत्य युद्धं कुरुते स्म कैटभः शान्ते च तस्मिन् एवं मुमुसपर्यायतो वर्षसहस्रपञ्चकं ग्लानिं विना च शान्तेन भीतेन च बालकेन च प्रभुपुमानैव करोति संयुगम् मध्ये रणं द्वौ